प्रागायुधं मुदगायुधं वादर्यग्रेकया सह रेखायुधोष्टजम् ॐ हां ब्रह्मणे नमः ॐ हां नागेभ्यो नमः ॐ हां रुद्राय नमः ॐ हां चन्द्राय नमः अपोपस्पृश्य ॐ हां विष्णवे नमः ॐ हां इन्द्राय नमः तिरपुष्यदर्भनिरस्य अग्निस्थापनदेशे गन्धपुष्पाक्षदैः सकलाराधनैः सुवर्जितम् उभयत्र त्रिशूलाकृतिना कुसत्रजेन वज्रीकरणम् शब्देन चतुष्पदन्यासंवस्त्रेण कुन्दस्या कुन्दरे समन्तात् श्रीयक्षपादं भोजेन विधाय श्रीगुरुस्वरूपदुष्करम् ईशानाग्रमिण्यस्य ॐ हां भागीश्वरी भागीश्वरासनाय भागीश्वरमूर्तये मावाहये दिव्यामृतशिशुमात्रम् श्यामामृतमदीं जातवासुजावनेन त्रजामि भागीश्वरी नमः संयुक्तं सोडभासुतरं करे